श्रुतिस्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत्पाद शंकरम् लोकशंकरम्। अपार करुणा सिंधुं ज्ञानदं शांतरूपिणं श्रीचंद्रशेखर गुरुं प्रणमामि मुदान्वहम्। श्री गुरुभ्यो नमः। हरिः ओम्। इदमुत्यत्पूरुतमम् पुरस्ताज्योतिस्तमासो वजुनावदस्थात् नूनम् दिवो दोहितरो विभातिर्गातुम् क्रीणवन्नुषसो जनाय अस्थोरुचित्रा उषसः पुरस्तान्विता एव स्वरावोद्धरेषु यो प्रदस्य तमासो द्वारोच्छन्तीरभ्राञ्छुजायः पावकाः उच्छन्तीरव्यचेतयन्त भोजान्द्राधो देयायोषसो मघोनीः अचित्रे अन्तः पणयस्य सन्त्वबुध्यमानास्तमासो विमध्ये उवित्सदेवीः सनयो नवो वायामो बभूजादोषसो वो अद्य येनानवग्वे अङ्गीरे तषग्वे सप्तास्ये रेवतीरेवदूषा यूयम् हि देवीरृतयुग्भिरश्वैः परिप्रजाथ भुवानानि सद्यः प्रबोधयन्ति ऋषसः ससन्तम् द्विपाच्चतुष्पाच्चरथाय जीवम्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम्।